अथ वेदोक्तं रात्रिसूक्तम्। ॐ रात्रिद्यात्यष्टर्चस्य सूक्तस्य कुशिकसौरभो रात्रिर्वा भरद्वाजो ऋषिः। रात्रिर्देवता गायत्री छन्दः देवी माहात्म्यपाठे विनियोगः। ॐ रात्रिर्व्यख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियो ओधिता और्वप्रा अमर्त्या निवतो देव्योद्वतः ज्योतिषा वाधते तमः निरुश्वसा आरमस्कृतोषसं देव्या आयति अपेदुहासते तमः सा नो अद्य यस्या वयन्नितेयामन्नविक्ष्महि वृक्षेण वसतिं वयः निग्रामा आसो अविक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावया आवृक्या अमृके यवयस्ते नमोऽर्म्ये अथा नः सुतरा भव उपमापेऽपि सत्तमः कृष्णं व्यक्तमस्थिता उषारुणेव यातय उपतेगा इवाकरं वृणीष्व दुहितर्दिवः रात्रिस्तोमन्न जिग्युषे हरिः ओम्।